हरिः ओं सुप्रभातं नमांसि। स्वस्ति सर्वेभ्यः। 26-द्विसहस्रतमे अब्दे फेब्रवरी मासस्य प्रथमः दिनाङ्कः। कलियुगाब्दः 27-100 श्रीविश्वावसु नाम संवत्सरः उत्तरायणं शिशिरऋतुः माघः मासः सौरमानरीत्या मकरमासस्य 19 दिनं शुक्लपक्षः तिथिः पूर्णिमा वासरः भानुवासरः नक्षत्रं पुष्यः योगः प्रीतिः करणं विष्टिः तदुपरि भवः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।